तथारा तस्मिन् वयमृतन्दुहानाः सुगन्धरे मधुरधुन्दुरिक्तं पुरन्धराय वृषभाय दृष्णवे असाढाय सहमानाय मेढसे इन्द्राय ज्येष्ठामुदमुद्दुहाना गुरुं वृणोति यजमानाय लोकं मूलं प्रजां वीरपतिं विदेय परास्ते धनुरुधिः पराचा गोभिर्नक्षत्रं पशुभिस्तनक्तम् अहद्भूयाद्यजमानाय मह्यम् अहन्नो अद्यधुविदे दधातु मूलन्नक्षत्रमिति यद्वदन्ति पराचीन भाषानुरुधिं दधामि शिवं प्रजायै शिवमस्तमह्यम् या दिव्या आपः सम्बभूवुः या अन्तरिक्षभूतपार्थिवीर्याः यासां साटा नियन्ति कामं तान् आपश्यद्विज्ञाना